ह्रीं त्रिपुरभैरवै स्वाहा। ह्रीं त्रिपुरभैरवै स्वाहा। ह्रीं त्रिपुरभैरवै स्वाहा। यदि इस मंत्र को सुनते समय आपको आंतरिक शक्ति, स्थिरता या साहस का अनुभव हुआ हो तो इस वीडियो को लाइक जरूर करें। गुप्त नवरात्रि की महाविद्या साधनाएं, तंत्र मंत्र और आत्मबल बढ़ाने वाले वीडियो पाने के लिए दिव्य शक्तियाँ चैनल को सब्सक्राइब करें और कमेंट में लिखें जय माँ त्रिपुर भैरवी। माँ की उग्र कृपा आपको शक्ति और विजय प्रदान करें।